व्यक्तमिदं न किञ्चिदभवत् प्राकृतप्रक्षये मायायां गुणसाम्यरुद्धविकृतौ त्वय्यागतायां लयम् नो मृत्युश्च तदामृतं च समभूत् तत्रैकस्त्वम् अशिष्यथाः किल परानन्दप्रकाशात्मना कालः कर्मगुणाश्च जीवनिवहाः विश्वं च कार्यं विभो चिल्लीलारतिमेयुषी त्वयि तदा निर्लीनता माययुः तेषां नैव वदन्ति असत्त्वमयि भो शक्त्यात्मनातिष्ठता नो चेत् किं गगनप्रसूनसदृशा भूयो भवेत्सम् एवं च द्विपरार्द्रकालविगतौ वीक्षांसि सृक्षात्मिका बिभ्राणे त्वयि चुक्षुभे त्रिभुवनी भावाय माया स्वयम् मायातः खलु कालशक्तिः अखिलादृष्टं स्वभावोऽपि च प्रादुर्भूय गुणान् विकास्य विददुः तस्याः सहायक्रिया मायासन्निहितो प्रविष्टवपुषा साक्षीति गीतो भवान् भेदैस्तां प्रतिबिम्बतो विविशिवान् जीवोऽपि नैवापरः कालादिप्रतिबोधिताथ भवता सञ्चोदिता च स्वयं माया सा खलु बुद्धितत्त्वम् असृजत् योऽसौ महानुच्यते तत्रासौ त्रिगुणात्मकोऽपि च महान् सत्त्वप्रधानस्वयम् जीवेऽस्मिन् खलु निर्विकल्पमहमिति उद्बोधनिष्पादकः चक्रेऽस्मिन् सविकल्पबोधकम् अहं तत्त्वम् महान् खल्वसौ सम्पुष्टं त्रिगुणैः तमोतिबहुलम् विष्णो भवत्प्रेरणात् सोऽहं च त्रिगुणक्रमात् त्रिविधता आसाद्य वैकारिको भूयस्तैजसताम् असंविति भवन् आद्येन सत्त्वात्मना देवानिन्द्रियमानिनो कृत दिशावार्तार्कपाश्यश्विनो वह्नीन्द्राच्युतमित्रकान् विधुविधि श्रीरुद्रशारीरकान् भूमन् मानसबुद्ध्यहङ्कृतिमिलच्चित्ताख्यवृत्यन्वितम्
तच्चान्तःकरणं विभो तव बलात् सत्त्वांशयेव सृजत् जातस्तैजसतो दशेन्द्रियगणः तत्तामसांशात् पुनः तन्मात्रं नभसो मरुत्पुरपते शब्दो जनित्वद्बलात् शब्दाद्व्योम ततः ससर्जित विभो स्पर्शम् ततो मारुतम् तस्माद्रूपमतो महोत्तचरसम् तोयम् च गन्धम् महीम् एवम् माधव पूर्वपूर्वकलनाद् आद्याद्यधर्मान्वितम् भूतग्राममिमम् त्वमेव भगवन् प्राकाशयस्तामसात् एते भूतगणाः ततेन्द्रियगणाः देवाश्च जाता पृथक् नो शेकुः भुवनाण्डनिर्मितिविदौ देवैरमीभिस्तदा त्वं नानाविधसूक्तिभिः नुतगुणः तत्त्वान्यमून्याविशन् चेष्टाशक्तिमुदीर्यतानि घटयन् हैरण्यमण्डम् व्यधाः अण्डम् तत्खलु पूर्वसृष्टसलिले अतिष्ठत् सहस्रम् समाः निर्भिन्दन् अकृथाः चतुर्दश जगद्रूपम् विराडाह्वयम् साहस्रैः करपादमूर्धनिवहैः निःशेष जीवात्मको निर्भातोऽसि मरुत्पुराधिप समां त्रायस्व सर्वा मयात् नारायण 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 नारायण